पुष्करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योस्तां विन्देयं पुरुषानहं यस्य प्रयतो भूत्वा योयाताद्यमन्तहं श्रियः पञ्चदशश्रीकामस्तदञ्जवेत् आनन्दः कप्तमश्चैव क्लीत इति विश्रुताः ऋषयस्येत्रयः पुत्राः स्वयं श्रीदेव देवता पद्मारणे पद्मपूर्वो पद्माक्षी पद्मसम्भवे पद्मां भजस्व पद्माक्षी भाव्यहम् अश्वदायि चकोदायि धनदायि महाधने धनं मे जुषतां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं अद्यद्राजाभिगोरथं प्रजानां भवति माता आयुष्पन्दं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां त्रियमीश्वरीं चन्द्रसूर्याच्च सर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमन्यर्धनं वायुर्धनं सूर्योधनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्वते वैनतेयसामं पिबतामं पिबतवृत्रः सौकं जपेत् सदा वर्षन्तु देवि भावनदिवो अभ्रत्यविद्युतः रोहन्तु सर्वबीजान्यवब्रह्मद्विषोजहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये वित्तमनोनुकूले पद्मादपद्मं मयि सन्निधत्सा या सा पद्मासनस्था दुकुलगणितटी पद्मपत्रायताक्षी गम्भीरा वर्तनाभिर्तनभरणमिदा शुभ्रवत्तोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैस्नापिता हेमकुम्भैः सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ताम्. ఎవరు కూడా ఫోన్లు చేయకూడదు, ఫోటోలు చేయకూడదు. పద్మప్రియే పద్మిని పద్మహస్తే పద్మాలయే పద్మదలాయతాక్షీ విశ్వప్రియే విశ్వమనోనుకూలే త్వత్పాదపద్మం మయి సన్నిధత్స్వ యా సా పద్మాసనస్థా విపులగణితలే పద్మపత్రాయతాక్షీ గంభీరా వర్తనాభిస్తనభరణమిదా ప్రవత్తోత్తరీయా లక్ష్మీర్దివ్యైర్గజేంద్రైర్మణిగణఖచితైः స్నాపితా హేమకుంభైः నిత్యం సా పద్మహస్తా మమ వసతు గృహే సర్వమాంగల్యయుక్తా లక్ష్మీం క్షీరసముద్రరాజతనయాం శ్రీరంగధామేశ్వరీం రాజీభూతసమస్తదేవ వనితాం లోకైకదీపాంకురాం గంగాధరాం త్వాం త్రైలోక్యకుటుంబినీం సరసిజాం వందే ముకుందప్రియాం సిద్ధలక్ష్మీర్మోక్షలక్ష్మీర్జయలక్ష్మీర్సరస్వతీ శ్రీర్లక్ష్మీర్వరలక్ష్మీశ్చ ప్రసన్నా మమ సర్వదా పరాంకుజౌపాదముభేదిముద్రాంకరైర్వహంతీం కమలాసనస్థాం బాలార్కకోటిప్రతిభాం త్రినేత్రాం భజేహమంబాం జగదీశ్వరీం తాం సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధకే శరణ్యే త్ర్యంబికే దేవి నారాయణి నమోస్తుతే. మహాదేవ్యై చ విద్మహే విష్ణుపత్న్యై చ ధీమహి తన్నో లక్ష్మీః ప్రచోదయాత్. భూమిర్భూమ్నాద్యోర్వరిణాంతరిక్షం మహిత్వా ఉపస్థే దేవ్యతి దేవ్యమన్నాదమన్నాద్యాజాతదే యత్వా క్రుద్ధః పరోపమన్యమాయతవర్య సుకల్పమగ్నే తస్తవ పునఃస్వస్తిపయామసి యత్తే మన్యుపరాప్తస్య పృథివీమనదధ్వతే ఆదిత్యా విశ్వే తద్దేవావదమాభరణ్ మనోజ్యోతిర్జితధామాద్యం విచ్ఛిన్నం యజ్ఞగోతమిమం దధాతు బృహస్పతిస్తనతాం మన్నో విశ్వే దేవా ఇహ మాదయంతాం. సప్తదే అగ్నే సమిధः సప్త జిహ్వాः సప్త ఋషయः సప్తధామ ప్రియాణి సప్తహోత్రాः సప్తధాత్వా యజन्ति సప్తయో నీరాప్రణవిద్యా ఆద్యన్నిషాణామయందుకే సప్తకే తస్సుకే సప్తేన ఆదిత్యా ఆద్యన్నిషాణామయంత వివత్వాగుం అదే. ज्योतिर्देव ज्योतिर्देन आदित्या आद्यन्जुषाणाभिजन्तो मेदिने देवी वसुन्धरा यास्वसुधा देवी वासवी ब्रह्मवर्चर्मणः देवी हिरण्यगर्भिणी देवी प्रदोपैः सदने सत्यायने सीता समुद्रवती सावित्री वा देवी मत्यङ्गी महाधरणी महाध्यतिष्ठत विष्णुपत्नीं महीं देवीं माधवीं माधवप्रिया लक्ष्मीं।